विश्वं विष्णुः वषकारः भूतभव्य भवत्प्रभुः भूतकृत भूतभृत भावः भूतात्मा भूतभावनः कूटात्मा परमात्मा मुक्ताना परमागतेः अव्ययः पुरुषः साक्षी क्षेत्रज्ञः अक्षरः योगः योगवेदानेता प्रधान पुरुषेश्वरः नारसिंहपुः श्रीमान केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुः भूतादेः निधिरव्ययः संभवः भावनः भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभूः शंभुः आदित्यः पुष्कराक्षः महास्वनः अनादिनिधनः धाता विधाता धातुरुत्तमः अप्रमेयः ऋषिकेशः पद्मनाभः अम्रप्रभुः विश्वकर्मा मनुः त्वष्टा स्थविष्ठः स्थविरः ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुब्धाम् पवित्रं मंगलम परम ईशानः प्राणः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतेः हिरण्यगर्भः भूगर्भः माधवः मधुसूदनः ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमः दुराधर्षः कृतज्ञः कृतेः आत्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरः व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धेः सर्वादेः अच्युतः वृषकपेः अमेयात्मा सर्वयोगविनिसृतः वसुः वसुम्नाः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतेः रुद्रः बहुशिराः बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहः महत्पाः सर्वगः सर्वविद्भानुः विश्वक्सेनः जनार्दनः वेदः वेद्विद् अव्यंगः वेदांगः वेद्वित् कवेः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्ट्रः चतुर्भुजः भ्राजिष्णुः भोजनं भोक्ता सहिष्णुः जगदादिजः अंघः विजय जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमः यमः वेद्यः वैद्यः सदायोगी वीरः माधवः मधुः अतीन्द्रिय महान् महाबलः महाबुधेः महावीर्यः महाशक्तेः महाद्युतेः अनिर्देश्यपुः श्रीमान अमेयात्मा महादृधृक् महेश्वासः महीभर्ता श्रीनिवासः सतागतेः अनिरुद्धः सुरानन्दः गोविन्दः गोविदापतेः मरीचेः दम्नः हसः सुपर्णः भुजगोत्तमः हिरण्यनाभः सुत्पाः पद्मनाभः प्रजापतेः अमृत्युः सर्वदृक् सिंहः संधाता संधिमान स्थिरः अजः दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुत्तमः धाम सत्यः सत्यपराक्रमः निमिषः अनिमिषः सृग्वी वाचस्पतेः उदारधीः अग्रणीः ग्रामणीः श्रीमान न्यायः नेता समीर्णः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनः
निवृत्तात्मा संवृतः संप्रमर्दनः असंवर्तकः वनेः अनिलः धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जिष्णुः नारायणः नृवरः असंख्येयः अप्रमेयात्मा विशिष्टः शिष्टकृत शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभः विष्णुः वृषपवा वृषोदरः वर्धनः वर्धमानः विविक्तः श्रुतिसागरः सुभुजः दुर्धरः वाग्मी महेन्द्रः वसुदः वसुः नैकरूपः बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरः मंत्रः चंद्रांशुः भास्करद्युतेः अमृतांशुद्भवः भानुः शशबिन्दु सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनः अनलः कामः कामकृत् कान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तः नैकमायः महाश्नः अदृश्यः व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टः विशिष्टः शिष्टेष्टः शिखण्डी नहुषः वृषः क्रोधः क्रोधकृत् कर्ता विश्वबाहुः महीधरः अच्युतः प्रथितः प्राणः प्राणदः वास्वानुजः अपाननिधेः अधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरः धुर्यः वरदः वायुवाहनः वासुदेवः बृहद्भानुः आदिदेवः पुरन्दरः अशोकः तारणः तारा शूरः शौरी जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभः अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धेयः ऋद्धः वृद्धात्मा महाक्षः गरुड्ध्वजः अतुलः शर्भः भीमः समयज्ञः हविर्हरेः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरः रोहितः मार्गः हेतुः दामोदरः सः महीधरः महाभागः वेगवान् अमिताश्नः उद्भवः क्षोभनः देवः श्रीगर्भः परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनः गुहः व्यवसायः व्यवस्थानः संस्थानं स्थानदः ध्रुवः परर्धेयः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामः विरामः विरजः मार्गः नेयः नयः अनयः वीरः शक्तिमताश्रेष्ठः धर्मः धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तः वायुः अधोक्षज ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरः दक्षः विश्रामः विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थः अनर्थः महाकोशः महाभोगः महाधनः अनिर्वण्यः स्थविष्ठः अभूः धर्म्युपः महामखः नक्षत्रनेमेः नक्षत्री क्षमः क्षामः समीहनः यज्ञः इज्यः महेज्यः क्रतुः सत्रम् सतागतेः सर्वदर्शी विमुक्तात्मा सर्वज्ञः ज्ञानमुक्तम् सुव्रतः
सुमुख सूक्ष्म सुघोष सुखद सुहृत मनोहर जितक्रोध वीरबाहु वेदारण स्वाप्न स्ववश व्यापी नैकात्मा नैकर्मकृत वत्सर वत्सल वत्सी रत्नगर्भ धनेश्वर धर्मगुप धर्मकृत धर्मी सत्सत्क्षरमक्षरम अविज्ञाता सहस्रांशु विधाता कृतलक्षण गभस्तिनैमेय सत्वस्थ सिंह भूतमहेश्वर आदिदेव महादेव देवेश देववृद्गुरु उत्तरो गोपते गोप्ता ज्ञानगम्य पुरात्न शरीरभूतभृत भोक्ता कपीन्द्र भूरिदक्षिण सोमप अमृतांशुद्भव भानु शशबिंदु सुरेश्वर औषधम जगत सेतु सत्यधर्म पराक्रम भूतभव्य भवन्नाथ पवन पावन अनल कामः कामकृत कांत काम कामप्रद प्रभु युगादिकृत युगावर्त नैकमाय महाश्न अदृश्य व्यक्तरूपश्च सहस्रजित अनंतजित इष्ट विशिष्ट शिष्टेष्ट शिखंडी नहुष वृष क्रोधः क्रोधकृत कर्ता विश्वबाहु महीधर अच्युत प्रथित प्राण प्रांड वास्वानुज अपान्निधेय अधिष्ठानम अप्रमत्त प्रतिष्ठित स्कंद स्कंदधर धुर्य वर्द वायुवाहन वासुदेव बृहद्भानु आदिदेव पुरंदर अशोक तारण तारा शूर शौरी जनेश्वर अनुकूल शतावर्त पद्मी पद्मनिभीक्षण पद्मनाभ अरविंदाक्ष पद्मगर्भ शरीरभृत महर्धेय ऋद्ध वृद्धात्मा महाक्ष गरुध्वज अतुल शर्भ भीम समयज्ञ हविर्हरेय सर्वलक्षण लक्षण्य लक्ष्मीवान समितिंचय विक्षर रोहित मार्ग हेतु दामोदर सह महीधर महाभाग वेगवान अमिताश्न उद्भव क्षोभन देव श्रीगर्भ परमेश्वर कर्णम कारणम कर्ता विकर्ता गहन गुह व्यवसाय व्यवस्थान संस्थानम स्थान ध्रुव परर्धेय परमस्पष्ट तुष्ट पुष्ट शुभेक्षण राम विराम विरज मार्ग नेय नय अनय वीर शक्तिमता श्रेष्ठ धर्म धर्मविदुत्तम वैकुंठ पुरुष प्राण प्रांड प्रणव पृथु हिरण्यगर्भ शत्रुघ्न व्याप्त वायु अधोक्ष ऋतु सुदर्शन काल परमेष्ठी परिग्रह उग्र संवत्सर दक्ष विश्राम विश्वदक्षिण विस्तार स्थावरस्थानु प्रमाणम बीजमव्ययम अर्थ अनर्थ महाकोश महाभोग महाधन अनिर्वर्ण स्थविष्ठ अभू धर्म्युप महामख नक्षत्र नेमेय नक्षत्री क्षम क्षाम समिहन यज्ञ इज्य महेज्य क्रतु सत्रम सतागते सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमुक्तम सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृत मनोहर जितक्रोध वीरबाहु वेदारण स्वाप्न स्ववश
व्यापी, नैकात्मा, नैक कर्मकृत, वत्सरः, वत्सलः, वत्सी, रत्नगर्भः, धनेश्वरः, धर्मगुप्, धर्मकृत, धर्मी, सत्सत्क्षरमक्षरम्, अविज्ञाता, सहस्रांशुः, विधाता, कृतलक्षणः, गभस्तिनैमेयः, सत्वस्थः, सिंहः, भूतमहेश्वरः, आदिदेवः, महादेवः, देवेशः, देववृद्गुरुः, उत्तरो गोपतेः, गोप्ता, ज्ञानगम्यः, पुरात्नः, शरीरभूतभृत्, भोक्ता, कपीन्द्रः, भूरिदक्षिणः, सोमपः, अमृतपः, सोमः, पुरुजित्, पुरुषोत्तमः, विनयः, जयः, सत्यसन्धः, दाशार्हः, सात्वतापतेः, जीवः, विनयिता साक्षी, मुकुन्दः, अमितविक्रमः, अम्भोनिधेः, अनन्तात्मा, महोदधिशयः, अन्तकः, अजः, महार्हः, स्वाभाव्यः, जितामित्रः, प्रमोदनः, आनन्दः, नन्दनः, नन्दः, सत्यधर्मा, त्रिविक्रमः, महर्षयः, कपिलाचार्यः, कृतज्ञः, मेदिनीपतेः, त्रिपदः, त्रिदशाध्यक्षः, महासिंहः, कृतान्तकृत, महावराहः, गोविन्दः, सुषिणः, कनकाङ्गी, गुह्यः, गभीरो गहनः, गुप्तश्चक्रगदाधरः, वेदाः, स्वाद्गः, अजितः, कृष्णः, द्रेयः, संकर्षणोच्युतः, वरुणः, वारुणो वृक्षः, पुष्कराक्षो महाम्नाः, भगवान् भगः आनंदी, वनमाली हलायुधः, आदित्यः, ज्योतिरादित्यः, सहिष्णुः, गतिसत्तमः, सुधन्वाखण्डपर्शुः, दारुणो द्रविणप्रदः, दिवः, सर्वदृग्व्यासः, वाचस्पतिरयोनिजः, त्रिसामा सामगः साम, निर्वाणभीष्टमभिषेक, संन्यासकृच्छमः शान्तो, निष्ठा शान्तिः परायणम्, शुभांगः शान्तिदः स्रष्टा, कुमुदः कुवलेशयः, गोहितो गोपतिर्गोप्ता, वृषभाक्षो वृषप्रियः, अनिवर्ती निवृत्तात्मा, संक्षेप्ताक्षेमकृच्छिवः, श्रीवत्सवक्षाः श्रीवासः, श्रीपतेः श्रीन्तावरः, श्रीदः श्रीशः श्रीनिवासः, श्रीनिधेः श्रीविभावनः, श्रीधरः श्रीकरः श्रेयः, श्रीमन्लोकत्रयाश्रयः, स्वक्षः स्वर्गः शतानन्दो, नन्दिर्ज्योतिर्गणनः, विजितात्मा विधेयात्मा, सत्कीर्तिश्छिन्न संशयः, उदीर्णः सर्वतश्चक्षुः, अनीशः शाश्वतस्थिरः, भूषयो भूषणो भूति, विशोकः शोकनाशनः, अर्चिष्मनर्चितः कुम्भो, विशुद्धात्मा विशोधनः, अनिरुद्धो प्रतीर्थः, प्रद्युम्नोमितविक्रमः, कालनेमिनिः वीरः, शौरी शूरजनेश्वरः, त्रिलोकात्मा त्रिलोकेशः, केशवः केशिहा हरिः, कामदेवः कामपालः, कामी कान्तः कृतागमः, अनिर्देश्यः पुरविष्णुः, वीरः अनन्तो धनञ्जयः, ब्रह्मण्यो ब्रह्मकृत ब्रह्मा, ब्रह्म ब्रह्मविवर्धनः, ब्रह्मविद् ब्राह्मणो ब्रह्मी, ब्रह्मज्ञो ब्राह्मणप्रियः, महाक्रमो महाकर्मा, महातेजा महोर्गः, महाक्रतुर्महायज्वा, महायज्ञो महाहवेः, स्तव्यः स्तवप्रियः स्तोत्रम्, स्तुते स्तोतारन्प्रियः, पूर्णः पूरयिता पुण्यः, पुण्यकीर्तिर्नाम्यः, मनोजवस्तीर्थकृ, वसुरेता वसुप्रदः, वसुप्रदो वासुदेवो, वसुर्वसुम्ना हवेः, सद्गतेः सत्कृतेः सत्ता, सद्भूतेः सत्प्रायणः, शूरसेनो यदुश्रेष्ठः, सन्निवासः सुयामुनः, भूतावासो वासुदेवः, सर्वासुनिलयो नलः, दर्पः दर्पादो दृप्तो, दुर्धरोऽथापराजितः, विश्वमूर्तिर्महामूर्ति, दीप्तमूर्तिर्मूर्तिमान्, अनेकरूपो व्यक्तो, शतामूर्तेः शतान्नः, एको न्याकः सवः कः, किं यत्तत्पदमनुत्तम, लोकबन्धुर्लोकनाथो,
माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरहा विषमः शून्यो घृताशीषोच्छलिश्चलः अमानी मान्दो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधसो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभूतावरः प्रग्रहो निग्रहो व्यग्रो नैक्षिंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतेः चतुरात्मा चतुर्भावः चतुर्वेद्वेदेकपात् समावर्तो निवृत्तात्मा दुर्जयः दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसांगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वात्सनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधेः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो धुम्बरोश्वत्थः चानुरान्ध्रानिषूद्नः सहस्रार्चः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरंगो चिन्त्यो भयकृद्भिनाशनः अनुबृहत्कृशः स्थूलो गुणगृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः विहायस्य गतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्व्यनः सदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनात्नत्मः कपिलः कपियव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरोद्रो कुण्डली चक्री विक्रम्युर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिना वरः विद्वत्तमो विद्भयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तश्री जित्मन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जन्नो जन्जन्मादेः भीमो भीम प्रक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणः प्रणवपनः प्रमाणः प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञात्यज्ञमयोऽन्तः यज्ञेषु यज्ञभूता वरः